श्री ऋणमोचन महागणपति स्तोत्रम। प्रिय दोस्तों नमस्कार। आज की इस वीडियो में हम आपको ऋण से मुक्ति पाने के लिए भगवान गणेश का ऋण मोचन महागणपति स्तोत्र सुनाने जा रहे हैं। दोस्तों कई बार ज़रूरत को पूरा करने या फिर किसी कारणवश व्यक्ति को कर्ज लेना पड़ जाता है, लेकिन कर्ज लेकर उसे चुकाना काफ़ी मुश्किल होता है। ऐसे समय में ऋण मोचन महागणपति स्तोत्र काफ़ी लाभकारी सिद्ध हो सकता है। कहा जाता है कि जो भी व्यक्ति ऋण मोचन स्तोत्र का नित्य प्रातःकाल पाठ अथवा श्रवण करता है, उसे 6 माह में कर्ज से छुटकारा मिल जाता है। शास्त्रों के अनुसार नियमित रूप से ऋण मोचन महागणपति स्तोत्र का पाठ करने से कर्ज से मुक्ति मिल जाती है। इसके साथ ही मन को शांति मिलती है, साथ ही साथ धन से संबंधित सभी समस्याओं से छुटकारा मिलता है, घर में सुख समृद्धि की बढ़ोतरी होती है। तो चलिए हम भगवान गणेश का ऋण मोचन महागणपति स्तोत्र का पाठ करते हैं। श्री ऋणमोचन महागणपति स्तोत्रम विनियोगः। ओम अस्य श्री ऋणमोचन महागणपति स्तोत्र मंत्रस्य भगवान शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थ जपे विनियोगः। स्तोत्रम्। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलांबरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्रांबरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वांबरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलांबरं नीलवर्णं। नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलांबरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्रांबरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वांबरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलांबरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्रांबरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वांबरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलांबरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्रांबरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वांबरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलांबरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्रांबरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वांबरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति।